गौरीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगति तद्विवर्तते। नमो देव्यै महादेव्यै शिवायै सत्तन्नमः। नमः प्रकृतिवज्रायै नेताः प्रणता स्मताम्। इदानीं यावत् प्रौढमनोरमायाम् अहन् इति नलोपो माभूत् इति मूलकारस्य पक्षम् आश्रित्य यथोद्देश्यपक्षे नलोपवारणं संभवं न वा इति उद्दिश्य शब्दरत्नकारः नलोप यथोद्देश्यपक्षे कथं नलोपवारणं कर्तुं शक्यम् इति धिया तत्पक्षं प्रथमतया उपस्थापितं शब्दरत्नकारेण। तत्र यत्पक्षम् उपस्थापितं परिभाषाम् आश्रित्य यतः परिभाषा अनित्या परिभाषायाः भाष्ये अदृष्टत्वात् सपक्षः न युक्त इति। अतः यथोद्देश्यपक्षे अधातुग्रहणं विना अर्थवदधातुरप्रत्यय प्रातिपदिकं सूत्रे अधातुग्रहणं विना नलोपवारणं न भविष्यति। अवगतम्? कथं न शुभुत्पत्तिरुक्ता इति उच्यते चेत् तिवादिभिः बाधात्, निरवकाशत्वेन तिवादिभिः बाधात्। यतो हि सर्वत्र यदि प्रातिपदिक संज्ञा स्यात् धातुग्रहणं सूत्रे न स्यात्, सर्वत्र यदि प्रातिपदिक संज्ञा स्यात् तदानीं लडादिविधौ अपि तिवादिविधौ अपि प्रातिपदिक संज्ञायां सत्यां सर्वत्र स्वादुत्पत्तौ तिवादिविधानस्य निरवकाशत्वं स्यात्। एवं च निरवकाशो विधि अपवादः भवति, अपवादश्च बाधको भवति। एतावता तेन तिवादिशास्त्रेण तेन लडादिविधायकशास्त्रेण तस्य सुपप्रत्ययस्य बाधः भविष्यति। अथ च प्रातिपदिकत्वं तु तत्र भविष्यत्येव। एतावता प्रातिपदिकम् उद्दिश्य यो हि नलोपप्रसङ्गः स च अस्त्येव इति कृत्वा तद्वारणाय अधातुग्रहणं चरितार्थम्। अवगतम्? अस्मिन्नेव पक्षे असत्वात् इति अनित्यत्वात् इति पक्षद्वयम् उपस्थाप्य तत्र कैयटेन यदुक्तं तदपि हेतुत्वेन उपस्थापयति। हेतुत्वेन मूले उपस्थापयति। मूले नहीं, तत्र शब्दरत्ने किं कथयति चेत् अत्र तत्र शब्दरत्ने पश्यतु, न च यथोद्देशेऽपि प्रत्यान्तत्वं भावित्वेन अकृतव्यूह परिभाषया फलाभावेन च संज्ञायाः अप्रवृत्तिरिति वाच्यम्। अवगतम्? अकृतव्यूह परिभाषायाः अनित्यत्वात् असत्वाच्च भविष्यति किंचित् फलम् इत्यभिसन्धिमात्रेण पक्षे संज्ञायाः प्रवृत्ते प्रगृह्यसंज्ञा प्रकरणे कैयटेन उक्तत्वाच्च तृतीयं हेतुम् उपस्थापयति। अतएव कैयटेन प्रगृह्यसंज्ञा प्रकरणे एवं उक्तं यद् यथोद्देश्य पक्षे किं भवति, केवलम् एतावन्मात्रेणैव यद् भविष्यति किंचित् प्रयोजनम् इति कथनमात्रेण इति संकेतमात्रेणैव झटित्येव प्रातिपदिक संज्ञा भविष्यति। अतः कालान्तरे तत्र प्रत्यान्तत्वं वा भवतु न वा भवतु तस्य चर्चा नास्ति। अस्य किमपि प्रयोजनं भविष्यति इति कृत्वा प्रातिपदिक संज्ञा भविष्यत्येव। यदा च प्रातिपदिक संज्ञा भविष्यत्येव तदा तु नलोपापत्तिः स्यादेव। तद्वारणाय सूत्रे अधातुग्रहणं कर्तव्यमेव यथोद्देश्य पक्षे। अवगतम्? यथोद्देश्य पक्षेन पर्युदासे लक्ष्य सिद्धे शंका समाधाने अत्र निर्दले। तर्हि किं जातम्? यथोद्देश्य पक्षे
अधातु इति पर्युदासः कृतः सूत्रे। एतावता अधातु पर्युदासेनैव प्रातिपदिक संज्ञायाः वारणं जातम्। अवगतम्? अतः अधातु पर्युदासेन तत्र प्रातिपदिक संज्ञा अहन इत्यादौ प्रातिपदिक संज्ञायाः वारणं जातम् अधातु ग्रहणं चरितार्थम्। तर्हि यथोद्देश्य पक्षः स्थापितः। कार्यकाल पक्षे इदानीं दोषः आगच्छति, तद्वारणाय समाधानं दीयते। तर्हि एकस्मिन् पक्षे यदि कस्मिंश्चिदपि पक्षे समाधानं यदि जायते चेत् तर्हि यदि पक्षद्वयं वर्तते तर्हि एकस्मिन् पक्षे यदि समाधानं जातं तर्हि द्वितीय पक्षम् आश्रित्य प्रश्नोत्थापनम् उचितं नास्ति। अवगतम्? अतः कार्यकाल पक्षे जातं दोषम् अपाकृत्य अधातु पर्युदासस्य सार्थकत्वं यदि प्रतिपाद्यते चेत् तर्हि एवं न वक्तुं शक्यते यत् यथोद्देश्य पक्षे कथं न एवं कृतम्। अवगतम्? एतावता यतोहि पक्षद्वयमपि शास्त्रे सिद्धमस्ति। यथोद्देश्य पक्षे अधातु ग्रहणेन तस्य तदतिरिक्त नलोपवारणस्य उपायः कश्चन नास्ति। एतावता दोषः अस्मिन् पक्षे अस्ति। अतः अस्मिन् पक्षे दोषवारणाय कृतं समाधानं कथमिति जिज्ञासा न कर्तव्या। एतावता मूले कार्यकालपक्षम् उद्दिश्य तावद् उच्यते। किमुच्यते? न च कार्यकालपक्षे प्रत्यान्तत्वेन पर्युदासो अस्तु इति वाच्यम्। मूले उक्तम् है ना। कार्यकाल पक्षे अर्थात यदा कार्यम तदा संज्ञा। कार्यकाल पक्षे नाम अर्थात अहन इत्यत्र यदा नलोप प्रसंगः तदानीं प्रातिपदिक संज्ञा। यदा कार्यम तदा संज्ञा। तर्हि यदा अहन इत्यस्य नलोप कार्यं कर्तव्यमस्ति तदानीं किं करिष्यामि? प्रातिपदिक संज्ञा। यतोहि तत्र प्रत्ययः नास्ति, प्रत्ययान्तं नास्ति। अनित् अच्छा एकं दातुम्। अत्र अहन् इत्यस्य नलोप प्राप्तिरेव कथमस्ति? यतोहि प्रातिपदिक संज्ञा कस्य भविष्यति? कस्य न भविष्यति? धातोः न भविष्यति। हैं? अवगतं न वा? यदि धातु ग्रहणं न स्यात् तर्हि धातोः प्रातिपदिक संज्ञा। हैं? तर्हि धातोः यदि प्रातिपदिक संज्ञा, अहन तु धातु नास्ति। अहन धातु तु नास्ति। यतोहि यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इति परिभाषया यम आगमनम् उद्दिश्य यदागमो विहितः स आगमः तद्गुणीभूतः आगमी गुणीभूतः सन् आगमग्रहणेनैव गृह्यते। अतएव हनमुद्दिश्य अडागमो विहितः हन धातु वर्तते। एतावता अडागम विशिष्टो यो अहन् तस्यापि धातुत्वम् अस्ति एव। अतएव तस्य प्रातिपदिकत्वम्। अवगतम्? अस्तु। तर्हि किमुच्यते कि यदा कार्यकाल पक्षे अहन् इति रूपं जातम् इतस्य इति सूत्रे निकारलोपः जातः। इदानीं नलोपः कर्तव्यः अस्ति। नलोप काले प्रातिपदिक संज्ञा अपेक्षिता भविष्यति। प्रातिपदिक संज्ञा भविष्यति, नलोप भविष्यति, नलोप प्राप्तिः। तद्वारणाय अधातु ग्रहणं कृतम् इति मूले उक्तम्। तत्र उच्यते एवं वक्तुं न शक्यते। कथमिति चेत् तर्हि यो हि इदानीं प्रत्ययः लुप्तः अस्ति, तिप् इत्यस्य तकारः यो हि लुप्तः छलङ्ग्यादिना, तस्य लुप्तस्य तकारस्य प्रत्ययलक्षणेन प्रत्ययलोपे अर्थात प्रत्यय लुप्ते सति तदाश्रितं कार्यं भविष्यत्येव। तो प्रत्यये सत्वे प्रत्यांत पर्युदासेन प्रत्यये सत्वे सूत्रे प्रत्यांत पर्युदासेन प्रत्यांतं परित्यज्य एव अर्थवत् शब्द स्वरूपस्य प्रातिपदिक संज्ञा भविष्यति इति कृत्वा
अतः प्रातिपदिक संज्ञा न भविष्यति। अतः कथम धातुग्रहण अधातुग्रहणं सूत्रे इति पूर्वपक्षिणा अयं पक्षः उपस्थापितः। तदुच्यते भोः प्रत्ययलक्षणम् उद्दिश्य किं क्रियते? प्रत्ययपर्युदासः न प्रवर्तते। यत्र प्रत्ययलक्षणेन प्रत्ययः आगच्छति तत्र तादृशं प्रत्ययम् उद्दिश्य प्रत्यान्तपर्युदासो न स्वीक्रियते। कथं न स्वीक्रियते? किमत्र मानं? तर्हि भवता किं पठितं? नगु सम्बुद्ध्योः इति सूत्रे। नोगी सम्बुद्ध्यो इति सूत्रेण कथं ज्ञापनं भवति इति जानन्ति भवन्तः। अतः मूलं न किमपि कथिष्यामि। यदि काचित् शङ्का अस्ति सा एव वक्तव्या। कथमिति चेत् राजन् सु इत्यवस्थायां सकारस्य लोपे कृते सति प्रातिपदिकत्वम् आश्रित्य अन्त्यस्य नकारस्य लोपप्रसङ्गः। तत्र यदि प्रत्ययलक्षणेन प्रत्ययम् आश्रित्य कार्यं क्रियते चेत् तर्हि तत्र प्रत्यान्तत्वं तस्य अन्तत्वं नास्ति। अन्तत्वं कुत्र गमिष्यति? प्रत्यये। एतावता अन्तत्वाभावे नलोपः प्रातिपदिकान्तस्य सूत्रेण नलोपः न स्यात्। अवगतम्? एतावता किं सिद्ध्यति? परन्तु सूत्रेण किं क्रियते? नलोप प्राप्ति एव यदा नास्ति तर्हि तत्र निषेध विधानस्य किं तात्पर्यम्? यदि प्रत्यय प्रत्यान्त पर्युदासमाश्रित्य क्रियते चेत् तर्हि नलोपस्य प्रसंग एव नास्ति अन्तत्वाभावात्। तर्हि नगि सम्बुद्ध्यो इति सूत्रेण निषेध विधानं व्यर्थं स्यात्। तस्मात् नलोपः नगु सम्बुद्ध्यो इति सूत्रेण नलो निषेध विधान सामर्थ्यात् एतद् ज्ञायते यत् प्रत्ययलोपे प्रत्ययलक्षणम् इति आश्रित्य प्रत्यान्त परिदासो न प्रवर्तते इति। अवगतम्? इति मूले उक्तम्। अत्र कथयति तदेव प्रथमं प्रकरणं। तदनन्तरं किम् उच्यते? कथम अन्यथा राजा इत्यादो न लोपः स्यात्। कथम अन्यथा? अर्थात यदि प्रत्ययलक्षणम् आश्रित्य प्रत्यान्त पर्युदासो प्रवर्तेत तर्हि भवद्भिरेव वक्तव्यं राजा इत्यादो न लोपः कथं स्यात्। अवगतम्? न भविष्यति इति मूले उक्तम्। तत्पक्षमाश्रित्य इदानीं कश्चन अन्यः पक्षः शब्दकारेण शब्दरत्ने उपस्थाप्यते। अवगतम्? इदानीं भवता किमुक्तं? राजा इत्यादि प्रयोगस्य सिद्धये भवता एवं उक्तं यद राजा इत्यत्र नकार लोप प्रसंगे प्रत्यय लक्षणमाश्रित्य प्रत्यांत पर्युदासो न प्रवर्तते इति सिद्धांतितः। परम अहं कथयामि अत्र राजन् इत्यस्य पुनरपि कृत्तद्धित समासाश्च इति सूत्रेण प्रातिपदिक संज्ञा भविष्यत्येव। राजन् इत्यत्र कृत्तद्धित समासाश्च इति सूत्रेण प्रातिपदिक संज्ञा भविष्यत्येव। तस्य न लोप प्रसंगः। कथम्? अवगतम्? राजा अत्र पूर्व पक्ष मादाय इदानीं शब्दरत्नकारः कथम अन्यथा राजा इत्यादौ न लोपः इति प्रसंगमाश्रित्य तत्पक्षे द्वितीयं पक्षम् उपस्थापयति प्रश्नमुखेन। कथम इति चेत्
नोगी संबुद्ध्यो इति निषेधेन तावत् अर्थवत् धातुर प्रत्यय प्रातिपदिकमिति सूत्रेण प्रातिपदिक संज्ञायाः निवारणम् अस्तु नाम तत्र क्लेशः नास्ति। परं राजन् इत्यस्य कृतद्धित समासाश्च इति सूत्रेण प्रातिपदिक संज्ञा भविष्यति। अवगतम्? कथं भविष्यति इति कथयिष्यामि, चिन्ता मास्तु। प्रथमं केवलम् एतद् ज्ञातव्यं, द्वितीयं पक्षम् उपस्थापयामि। राजन् इत्यत्र कृतद्धित समासाश्च इति सूत्रेण प्रातिपदिक संज्ञा भविष्यति। कथं भविष्यति? राज्रि धातु वर्तते, तत्र राज्रि धातोः उणादि प्रत्ययो भवति। राज्रि धातोः उणादि प्रत्ययो भवति। स च उणादि प्रत्ययः यो हि भवति स च धातु प्रत्ययः कृत प्रत्यय इति उच्यते। उणादि प्रत्यय कृत प्रत्ययत्वेन गृह्यते। अवगतम्? तो राज्रि धातोः एकं सूत्रम् अस्ति उणादि प्रकरणे। कनिन् न्यू वृषि तक्षि राजी धन्वी द्यू प्रतिदिवः। किं सूत्रमस्ति? कनि न्यू वृषि तक्षि राजी धन्वी द्यू प्रतिदिवः इति एकं सूत्रं वर्तते। अनेन सूत्रेण कनिन् प्रत्ययो भवति। अवगतम्? ध्यानं दातव्यम्। अस्माभिः किं पठितं पूर्वम्? उणादयो अव्युत्पन्नानि। उणादयो ये अव्युत्पन्नाः भवन्ति तेषां शब्दानां सिद्ध्यर्थम् उणादि प्रकरणे परञ्च व्युत्पन्नान्यपि उणादयो व्युत्पन्नानि अपि भवन्ति इत्यपि पक्षः अस्ति। अवगतम्? तो यदा राज्रि धातोः कनिन् प्रत्ययः कनिन् प्रत्यये सति यदा राजन शब्दस्य सिद्धिः भवति चेत् तर्हि अत्र राजन् इत्यस्य उणादि प्रत्ययस्य कृत प्रत्ययत्वेन विहितत्वात् कृदन्तो अयं शब्दः। तर्हि कृदन्त शब्दः। अवगतम्? अवगम्यते न वा? हठात् अवगम्यते किल? हाँ, पूर्वपक्षः। इदानीं पूर्वपक्षं केचन कथयति भोः राजन् इत्यादौ भवतु नाम तावत् अर्थवत् धातुर प्रत्यय प्रातिपदिकम् इति सूत्रेण प्रातिपदिक संज्ञा मास्तु, परञ्च कृतद्धित समासाश्च इति सूत्रेण तु प्रातिपदिक संज्ञा भविष्यत्येव। अवगतम्? तदेव उच्यते मूले। मूले यथा अहं कथयामि तथा मूलं पाठयामि शब्दरत्नम्। अतएव शब्दरत्नम् उद्दिश्य एव तावत् द्रष्टव्यम्। न च राजा इत्यादौ न च कृदन्तत्वात् प्रवृत्तिः। कृदन्तत्वात् न च इति द्वारा प्रारभ्यते। एतावता कथं प्रवृत्ति इति पूर्वम् अस्माभिः ज्ञातव्यम्। तर्हि राज्रि धातोः कनिन् प्रत्यये सति कनिन् प्रत्ययस्य उणादि प्रत्ययस्य कृत प्रत्ययत्वात् राजन शब्दस्य कृदन्तत्वात् तस्य प्रातिपदिक संज्ञा भविष्यति। अवगतम्? तर्हि अस्याम् अवस्थायां प्रातिपदिक संज्ञायां पुनः ललोपापत्तिः स्यात्। अवगतम्? तर्हि कथयति नहि भो कस्मिन् प्रसंगे इयं चर्चा वर्तते? नौगी संबुद्ध्यो राजन् इत्यादौ नौगी संबुद्ध्यो इति सूत्रेण प्रत्ययलोपे प्रत्यय लक्षणमाश्रित्य प्रत्यांत परिविदासो न प्रवर्तते इति उच्यते। तस्मिन् पक्षे यत् समाधानं कृतं तदा उच्यते तस्मिन् पक्षे प्रत्यांत परिविदासेन वारणं भवतु नाम, परञ्च राजन शब्दस्य कनिन् प्रत्यांतत्वात्
कनिन् प्रत्ययस्य कृदन्तत्वात् तदा तस्य प्रातिपदिक संज्ञा। अवगतम्? तदुच्यते न च राजा इत्यादौ कृदन्तत्वात् प्रवृत्तिः। अत्रापि एतावत् पर्यन्तम् एवं वक्तुं न शक्यते यत् कृदन्तत्वात् तस्य प्रवृत्तिः भविष्यति। कथयति कथम्? तत्र उत्तरमुखेन समाधानं कथयति शब्दरत्नकारः। तत्रापि अर्थात कृतद्धित समासास्य इति सूत्रेपि प्रातिसंज्ञा केन सूत्रेण भविष्यति? कृदन्तत्वात्। कृदन्तत्वात् कृतद्धित समासास्य इति सूत्रेण प्रातिपदिक संज्ञा। तर्हि उत्तरमुखेन कथयति नैव भवता यदुच्यते यद् रात्रि धातोः कनिन् प्रत्यये सति कृदन्तत्वात् तस्य कृतद्धित समासास्य इति सूत्रेण प्रातिपदिक संज्ञा अस्तु इति वाक्यं न च वाक्यं। कथमिति चेत् तत्रापि अप्रत्ययः इत्यस्य सम्बन्धात्, यतोहि तस्मिन् सूत्रे, कस्मिन् सूत्रे? कृतद्धित समासाश्च सूत्रेपि अर्थवत् धातुरो प्रत्ययः प्रातिपदिकम् इति सूत्रे यत् अप्रत्ययः इति पदं वर्तते तस्य पदस्य सम्बन्धः कृतद्धित समासाश्च सूत्रेपि अस्ति। तस्य सम्बन्धः एतेन कृतद्धित समासाश्च सूत्रे अप्रत्यय इत्यस्य संबंधे जाते अप्रत्यय इत्यस्य कीदृशः अर्थः भविष्यति? कृद इतर प्रत्यय, यतोहि कृत प्रत्ययान्तस्य प्राप्त संज्ञा क्रियते एव। अप्रत्यय इत्यस्य कः अर्थः? प्रत्ययं भिन्नम्। अप्रत्यय इत्यस्य अर्थः प्रत्यय भिन्नम् इत्येव अर्थः क्रियते। तर्हि तस्य सम्बन्धः कस्मिन् वर्तते? कृतद्धित समासाश्च सूत्रे। तर्हि कृतद्धित समासाश्च सूत्रे अप्रत्यय इत्यस्य अर्थस्य संयोजनं कृत्वा अस्य सूत्रस्य कीदृशः अर्थः भविष्यति? कृद इतर प्रत्यय भिन्न प्रत्यय इत्यस्य प्रत्यय भिन्नस्य कृदितर प्रत्यय भिन्नस्य तद्धितेतर प्रत्यय भिन्नस्य प्रातिपदिक संज्ञा से किं भविष्यति? कृदितर प्रत्यय भिन्नस्य तद्धितेतर प्रत्यय भिन्नस्य। ध्यानं दातव्यम्। अवगतम्? इदानीं ध्यानं राजन् वर्तते, अत्र सु भविष्यति राजनसु। अत्र राजनसु इत्यत्र कृदितर भिन्न प्रत्यय भिन्न, ये होना चाहिए ना अर्थ। तो कृदितर भिन्न प्रत्यय भिन्नस्य प्रातिपदिक संज्ञा तत्परित्यज्य इत्यर्थः। तो राजनसु इत्यत्र कृदितर भिन्न प्रत्ययः कः वर्तते? सु इति प्रत्ययः। सु इति प्रत्ययः। तो तत्प्रत्यय विशिष्ट एव वर्तते, तद प्रत्ययतर भिन्न प्रत्ययः नास्ति। अवगतम्? नास्ति, नावगतम्। इदानीं पश्यतु, राजनसु कृतद्धित समासास्ति सूत्रेण भवता उच्यते यत्र अस्य प्रातिपदिक संज्ञा भविष्यति। अहं कथयामि अर्थवत् धातुरः प्रत्ययः प्रातिपदिकम् इति सूत्रे अप्रत्ययः इति वर्तते। तस्य अर्थः भवति प्रत्ययं वर्जयित्वा, प्रत्ययं वर्जयित्वा। तर्हि तस्य सम्बन्धः कृतद्धित समासाश्च सूत्रे आगच्छति। तर्हि कृत इतर प्रत्यय भिन्नं यद् भवति तद् भिन्नं यत्
तस्यैव प्रातिपदिक संज्ञा प्रत्यान्तस्य प्रातिपदिक संज्ञा न भवति न पूर्व सूत्रे न यदि प्रत्यांतं वर्तते तस्य प्रातिपदिक संज्ञा न भविष्यति अतः प्रत्यांतं वर्जित्वा इति अर्थः अस्माभिः ध्यातव्यः तर्हि कीदृशः प्रत्ययः स्यात् यस्य वर्जनम् अपेक्षितम् अस्ति कृदतर भिन्न यः प्रत्ययः तद्भिन्नस्य कृदन्तस्य प्रातिपदिक संज्ञा तद्धित इतर प्रत्यय भिन्न तद्भिन्नस्य प्रातिपदिक संज्ञा अत्र कृदन्त शब्दः कः राजन् तदितर प्रत्ययः कः सु सु अस्त्येव तद इतर भिन्नं नास्ति तदितर प्रत्यांत भिन्नत्वं स्यात् प्रत्यय भिन्नत्वं स्यात् अत्र प्रत्ययत्वं तु अस्त्येव अतएव प्रत्यय परिदासः अत्रापि प्रवर्तेत तर्हि अत्रापि प्रत्यय परिदासः प्रवर्तेत तर्हि कृतद्धित समासास्य इति सूत्रेणापि केनापि प्रकारेण अत्र प्रातिपदिक संज्ञा अवगतम् नावगतम् कृत प्रत्यय से भिन्न जो प्रत्यय उस प्रत्यय से भिन्न होना चाहिए प्रातिपदिक संज्ञा करने के लिए ये अर्थ होगा क्योंकि अप्रत्यय का संबंध किसमें जाएगा कृतद्धित समासास्य में तो अप्रत्यय का अर्थ क्या होगा प्रत्यय भिन्न क्योंकि कृदंत की आप प्रातिपदिक संज्ञा कर ही रहे हो इसीलिए कृदंत तो उसमें रहेगा अर्थ होगा कृत से इतर जो भिन्न प्रत्यय उस प्रत्यय से भिन्न होना चाहिए तभी कृदंत की प्रातिपदिक संज्ञा होगी तो कृत प्रत्यय कौन हो गया कृत प्रत्यय शब्द कौन हो गया राजन तदितर प्रत्यय कौन हो कह प्रत्यय सुप्रत्यय अस्त्येव तदितर भिन्नत्वं नास्ति तर्हि कृतद्धित समासास्य इति सूत्रेणापि प्रातिपदिक संज्ञा न भविष्यति अवगतम् राजन् इत्यस्य तु भविष्यति नहीं न भविष्यति कथं न भविष्यति राजन् इत्यत्रापि प्रातिपदिक संज्ञा न भविष्यति यतो हि राजन् इत्यस्य प्रातिपदिक संज्ञा कदा भविष्यति यदा कृततर भिन्न प्रत्यय भिन्नं यदा स्यात् तदा प्रातिपदिक संज्ञा भविष्यति राजन् शब्दात् वर्तते राजन् शब्दात् प्रातिपदिक संज्ञा क्रियते राजन् शब्दस्य प्रातिपदिक संज्ञा केन सूत्रेण क्रियते कृतद्धित समासास्य नलोपस्य प्रसंगः कदा भविष्यति यदा सु आगच्छति तदा एव प्रातिपदिक संज्ञां सत्यां सु आगमिष्यति सु आगमनानन्तरं तदनन्तरं सु इत्यस्य लोपः तदनन्तरं तत्र नकार लोपः अवगतम् तो इदानीं प्रातिपदिक संज्ञायां सत्यां किं भविष्यति सु कृदन्तात्वात् प्रातिपदिक संज्ञां सत्यां किम् उच्यते सु इति उच्यते तर्हि सु इति सत्वे राजन शब्दस्य प्रातिपदिकत्वं कृतद्धित समासास्य इति सूत्रेण कथमपि न भवितुं शक्यते कथम् इति चेत् यतो हि तत्रापि अप्रत्यय इत्यत्र आगच्छति अप्रत्यय इत्यस्य तात्पर्यं भवति प्रत्ययं वर्जित्वा तर्हि उच्यते कीदृशं प्रत्ययं वर्जित्वा तो कृदतर प्रत्यय भिन्नं यत् कृदन्तं पदं तस्य प्रातिपदिक संज्ञा अत्र कृदन्त प्रत्ययः कनिन प्रत्ययः कृत प्रत्यांत शब्दः कः राजन शब्दः तदितर प्रत्ययः कः सु स च सु अस्त्येव एतावता तदतिरिक्तरं तद्भिन्नत्वं नास्ति तर्हि कृतद्धित समासास्य इति सूत्रेणापि प्रातिपदिक संज्ञा न भविष्यति अतः येन केनापि पूर्वपक्षिणा एवं उक्तं कि नहीं भवतु नाम अर्थवत् धातुर प्रत्यय इति प्रातिपदिक संज्ञेन सूत्रेण प्रातिपदिक संज्ञा न स्यात् परञ्च कृतद्धित समासास्य इति सूत्रेण तु प्रातिपदिक संज्ञा भविष्यत्येव तर्हि तदा उच्यते नहीं हो राजन सु इत्यवस्थायां राजन शब्दस्य कृत प्रत्यांतत्वेपि तस्य प्रातिपदिक संज्ञा न भविष्यति यतो हि तत्रापि अप्रत्ययः इत्यस्य सम्बन्धः अप्रत्ययस्य सम्बन्धत्वे तस्य सूत्रस्यमर्थः कृदतर भिन्न प्रत्यय भिन्नं यत् पदं तस्य प्रातिपदिक संज्ञा कुत्र नहीं एतत् कार्यकालपक्षे एकं कार्यकालपक्षस्य उपस्थापनं विहितं राजनसु इत्यवस्थायां तत्र अर्थवत् धातुर प्रत्यय प्रातिपदिक सूत्रेण प्रातिपदिक संज्ञा न भविष्यति कथं न भविष्यति यतो हि प्रत्यांत परिदासः प्रवर्तते तर्हि उच्यते तत्र न प्रत्यांत परिदासः
कृतधित समासास्य इति सूत्रे प्रत्यान्त परिदासः नास्ति। तर्हि कृतधित समासास्य सूत्रे इति सूत्रेण कृदन्तत्वात् अत्र प्राप्तसंज्ञा भवतु नाम। तर्हि उच्यते नहीं अत्रापि न भविष्यति। कथमिति चेत् तत्सूत्रात् अत्रापि प्रत्ययस्य अप्रत्यय इत्यस्य सम्बन्धः। अप्रत्यय इत्यस्य सम्बन्धः तेन किं कृदितर भिन्न प्रत्यय भिन्नं यत् कृदन्तं पदं तदितेतर भिन्न प्रत्यय भिन्नं यत् तद्धितान्तं पदं तस्य प्राप्तसंज्ञा स्यात् इत्याकारकः अर्थः कृतधित समासास्य इति सूत्रस्य वर्तते। अवगतं? तदेव उच्यते कि तत्रापि नाम कृतधित समासास्य इति सूत्रेपि अप्रत्यय इत्यंशस्य सम्बन्धः कृदंशेऽपि वर्तते तद्धितांशेऽपि वर्तते। तेन कृतधित समासास्य इति सूत्रस्य कीदृशः अर्थः कृत तद्धितान्तातिरिक्त प्रत्यय भिन्नस्य प्रातिपदिक संज्ञा भविष्यति। कृत तद्धितान्तातिरिक्त प्रत्यय भिन्नस्य प्रातिपदिक संज्ञा भविष्यति इति अर्थः। परं च अत्र कृदितर भिन्न प्रत्ययः सुप्रत्ययः स अस्त्येव एतावता तद्भिन्नत्वं नास्ति। तद्भिन्नत्वाभावे अत्रापि प्रातिपदिकसंज्ञा न भविष्यति। प्रत्यय इत्यस्य सम्बन्धः न क्रियते चेदपि तत्र तदर्थः प्रतीतिः भवति एव। नहीं, तदर्थ प्रति नहीं। कृदन्तस्य यदि प्रत्यय इत्यस्य सम्बन्धः न क्रियते चेत् एतत् भवत्येव भवत्येव। यदि न क्रियते चेत् कदाचित् एवम् उच्यते तर्हि प्रातिपदिकसंज्ञां का क्षति कार्यकालपक्षे। यतोहि प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन प्रत्ययपरिदासो न भवति। तर्हि प्रत्ययपरिदासो न भवति चेत् तर्हि कृतधित समासास्य इति सूत्रेण तस्य प्रातिपदिकत्वम् अस्ति। कार्यकालपक्षे प्रातिपदिकत्वम् अस्ति तर्हि न लोपप्रसंगः। अतः उच्यते नहीं कृतधित समासास्य इति सूत्रेणापि प्रातिपदिकसंज्ञा न यतोहि सम्बन्धः। हाँ एवं उच्यतां कि अत्र कृतधित समासास्य इति सूत्रे अप्रत्ययस्य सम्बन्धः अस्ति। तत्र किं मानं तत्र किं प्रमाणं यत् कृतधित समासास्य सूत्रे अप्रत्ययस्य सम्बन्धः अस्ति। स मूले तत्र शब्दरत्ने स्वयमेव लिखति शब्दरत्नकारः। अतएव अर्थात कृतधित समासास्य इति सूत्रे प्रत्यय अप्रत्ययस्य सम्बन्धः सत्वादेव। अप्रत्यय इत्यस्य तात्पर्य अतएव नाम कृतधित समासास्य इति सूत्रे अप्रत्ययस्य सम्बन्धः अस्त्येव इति कृत्वा दाक्षी दिदिक्षु इत्यादौ परादिवद्भावेन न सुपोलुक। प्रमाणं किं कथयति? यतः कृतधित समासास्य इति सूत्रे अप्रत्यय इत्यस्य सम्बन्धः अस्ति तस्मात् दाक्षी दिदिक्षु इत्यादि स्थले परादिवद्भावेन सुपो लुक न भवति। यदि संबंधः नास्ति चेत् तर्हि सुपो लुक प्रवृत्तिः। तर्हि सुपो मोटे शब्दों में समझवाइए बात। अब कैसे होगा इसकी चर्चा आप करेंगे। कथम परादिवद भावेन संबंधे सत्वे परादिवद भावेन सुपो लुक न भवति इति कथम। दिदृक्षु इत्यादौ परादिवद भावेन सुपो लुक न भवति कथम इति ध्यातव्यम्। परंच सामान्येन एवं ज्ञातव्यम् यदि संबंधः न स्वीक्रियते चेत् कृतधित समासास्य इति सूत्रे तदा दाक्षी दिदृक्षु इत्यादौ सुपलोप प्रसंगः। अवगतम्? कथम प्रसंगः कथम समाधानम् इति चेत् ध्यातव्यम्। हाँ तदेव कथयामि कि अप्रत्यय इत्यस्य सम्बन्धः अस्ति। तर्हि तस्य सूत्रस्य कः अर्थः? प्रत्यय भिन्नः। कीदृश प्रत्यय भिन्नः? कृत इतर प्रत्यय भिन्नः। कृत इतर प्रत्यय भिन्नः। भिन्नं यत् तस्य प्रातिपदिक संज्ञा।
कृतधित समासास सूत्रेण कृत इतर भिन्न प्रत्यय भिन्नस्यैव प्रातिपदिक संज्ञा कृतधित समासास इति सूत्रेण अयम अर्थः भविष्यति। तद्धित इतर प्रत्यय भिन्नस्यैव तद्धितान्तस्य प्रातिपदिक संज्ञा। अत्र राजनसु इत्यादि स्थले कृत प्रत्ययः कनिन प्रत्ययः तदितर प्रत्ययः सु प्रत्ययः सच सु प्रत्ययः अस्त्येव एतावता तद इतर प्रत्यय भिन्नत्वं नास्ति। तदितर प्रत्यय भिन्नत्वं नास्ति चेत् तर्हि तस्य प्रातिपदिक संज्ञा न भविष्यति। अवगतं? कथमिति चेत् तत्रापि प्रत्यय परिविदासो प्रवर्तते। तत्रापि प्रत्यय परिविदासो एतेन किं ज्ञायते यत् कृतधित समासास इति सूत्रेऽपि अप्रत्ययस्य सम्बन्धः अस्ति। अस्य सम्बन्धत्वे उदाहरणं प्रस्तौति शब्दरत्नकारः। दाक्षी इत्यादौ ध्यानं दातव्यं। दक्षस्यापत्यं दाक्षी इति भवति। तर्हि दक्ष शब्दात् गोत्रापत्ये अर्थे ई प्रत्यये जाते दाक्षी शब्दः। दाक्षी शब्दात् औ विभक्तौ दाक्षी औ इत्यवस्थायाम् इदानीं पूर्वसवर्ण दीर्घे कृते दाक्षी इति द्वितीय प्रथमा द्विवचने रूपं भवति। अवगतं? दृश धातोः सनासंक्षभिक्षादिभ्य उ इति सूत्रेण उ प्रत्यये कृते अवगतं? तो उ प्रत्ययः कृदन्त प्रत्ययः। उ प्रत्ययः दिदृक्षु इति शब्दे जाते अविभक्तौ पूर्वसवर्णे दीर्घे कृते दिदृक्षु इति रूपं भवति। इदानीं रूपस्य साक्षात् स्वरूपम् एवं भवति। दाक्षी दक्ष शब्दात् गोत्रापत्ये अर्थे दाक्षी इति दाक्षी शब्दस्य प्रथमा द्विवचने औ दाक्षी औ प्रथमो पूर्वसवर्ण इति सूत्रेण पूर्वसवर्ण दीर्घे दाक्षी इति दीर्घिकारे दाक्षी इति रूपम् इदानीं सिद्ध्यति। दिदृक्षु इत्यादौपि सनासंक्ष भिक्षादिभ्य इति सूत्रेण उ प्रत्यय कृते दिदृक्षु शब्दात् प्रथमा द्विवचने औ प्रत्यय जाते दिदृक्षु औ इति जाते पूर्वसवर्णे दीर्घे कृते दिदिक्षु इति रूपं भवति। अवगतं? ध्यानं दातव्यम्। यदि अत्र अप्रत्ययः इत्यस्य सम्बन्धः नास्ति कुत्र कृतधित समासस्य सूत्रे यदि अप्रत्यय इत्यस्य सम्बन्धः नास्ति चेत् तर्हि दाक्षी औ दाक्षी औ इत्यत्र औ इति यो हि प्रत्ययः वर्तते यदा दाक्षी इति रूपं जातं तदा परादिवद्भावेन परादिवद्भावेन अत्र ईकारस्य प्रातिपदिकस्य अव्ययस्य अव्ययत्वेन प्रातिपदिकस्य अव्ययत्वेन अवयवत्वेन दीर्घिकारस्य है ना। तो दाक्षी औ इति स्थले परादिभाव वद्भावः यदा क्रियते चेत् तर्हि ईकारस्य हरस्व प्रसंगः हरस्व अस्ति। अवगतम्? औकारस्यापि हरस्वत्वं स्यात्। तर्हि सुपः लोप विधायकं सूत्रं किमस्ति? अन्यदपि किमपि सूत्रमस्ति? ओहो दीर्घस्थले हरस्वकारस्थले एकं सूत्रमस्ति एङ्गन्तात् एङ्गन्तात् हरस्वान्तात् चाङ्गात् हल् लुप्यते एक संबुद्धिस्थले। एकं सूत्रं किम् अस्ति? हलङ्ग्याभ्यो दीर्घात् सूतिसि अपृक्तं हल् इति एकम्। अन्यत्
सुपो धातु प्रातिपदिक। तो प्रातिपदिकस्य अवयवस्य सुपो लुक भवति इति सूत्रत्रयमस्ति। तर्हि संबुद्धि विवक्षायां लोप विधायकं यत् सूत्रम् अस्ति तस्य सूत्रस्य आवश्यकता नास्ति इदम्। इदानीम् अस्माकं पार्श्वे सुप्त्वम् अभीप्सितमस्ति, एवं च तत्र पूर्ववर्णे प्रत्ययस्य अवयवत्वम् अपि स्वीकर्तव्यमस्ति। दाक्षी औ इति यदा स्थितिः वर्तते तर्हि अत्र परादिवद्भावेन एकः परादिवद्भावः, एकः पूर्वान्तवद्भावः। तो पूर्वान्तवद्भावेन किं क्रियते? पूर्वान्तवद्भाव शब्दस्य का अर्थः? अस्य किं तात्पर्यम्? यो अयम् एकादेशः सः पूर्वस्य अन्तवत्। ध्यानं दातव्यम् इति ध्यानं दातव्यम्। परादिवद्भावस्य किं तात्पर्यम्? अतदेशः क्रियते तस्य अवयवत्वेन स्वीक्रियते इत्यर्थः, इत्येव तात्पर्यम्। तर्हि ध्यानं दातव्यम्। अत्र यो अयम् एकादेशः, कीदृशः एकादेशः? कीदृशः एकादेशः? अत्र पूर्वरूप एकादेश, दीर्घादेशः। दाक्षी औ इत्यादि स्थले इदानीं पूर्वसवर्ण दीर्घः क्रियते न? तो एकादेशः का? पूर्वसवर्ण दीर्घः। पूर्वसवर्ण दीर्घः कस्य कस्य? इकारस्य औकारस्य। पूर्वः वर्णः कः? इकारः। परः वर्णः कः? औकारः। पूर्वस्य अन्तवत्, पूर्वस्य इकारस्य अन्तवत्वेन किं क्रियते? औकारम्। औकारः यः वर्तते तदेव स्वरूपम् इकारस्य पूर्वान्तवद्भावेन। परादिवद्भावेन औकारस्य यद् रूपं तच्च रूपम् इकारस्य यद् रूपं वर्तते तदेव भविष्यति, न? तर्हि अत्र ध्यातव्यं। तर्हि दाक्षी इत्यादौ इकारः यो वर्तते ह्रस्वीकारः स च तद्धित प्रत्यान्तः, तद्धित प्रत्ययः स च औ ज वर्तते सुप् प्रत्ययः, औ वर्तते। तो एकेन भावेन तद्धितान्तम् आगच्छति, एकेन भावेन सुप्त्वम् आगच्छति, एकेन भावेन। समझ रहे हो कि नहीं? दाक्षी औ इत्यस्य पूर्ववर्णः इकारः, तस्य अन्तवद्भावः अभीप्सा अस्ति। यो हि इकारः वर्तते स च इकारः तद्धित प्रत्ययः। अतएव तद्धित प्रत्यान्त विशिष्टत्वं तद्धितान्तत्वम् औकारेऽपि गमिष्यति, औकारेऽपि। अवगतम्? यदि च इकारस्य परादिवद्भावेन क्रियते चेत् तर्हि औकारस्य सुप्त्वात् अत्रापि सुप्त्वं स्यात्, अत्रापि। तर्हि पूर्वान्तवद्भावेन परादिवद्भावेन च, तो परादिवद्भावेन सुप्तत्वं, पूर्वान्तवद्भावेन तद्धितान्तत्वं। तर्हि अहं कथयामि, अत्र परादिवद्भावेन सुप्त्वं यदा आगमिष्यति तर्हि सुप्त्वे सति दाक्षी दीर्घ वर्तते न वा? अस्ति। दीर्घ अस्ति तर्हि हलन्यावो दीर्घात् सूतिस्य पृक्तं हल इति सूत्रेण सुलोपः औलोपः स्यान्नाम। औलोप होना चाहिए ना? अरे इकार लोप, प्रत्यय ही का लोप हो गया ना भाई। परादिवत भाव करोगे तो दाक्षी जो करोगे औ वचन में औ का ही लोप हो जाएगा। अहो ध्यानं दातुं पुनः हलन्याभ्यो दीर्घात् सूतिस्य पृक्तं किम् उच्यते? हलन्तात् परं दीर्घो यौ ज्ञापो तस् सूतिसि इत्येतद् अपृक्तं। हाँ, सूतिसि इति अपृक्तस्य हलः लोपः दीर्घात् परे। सत्यं सत्यं।
सत्यम अत्र दाक्षी इति वर्तते है तो सुप्त्वमादाय सुपो धातु हाँ इति अनेनैव भविष्यति सुपो धातु प्रातिपदिकयोः इति सूत्रेण सुप्त्वमादाय सुपो लुक् भविष्यति एवमेव दिदिक्षु इत्यादौ अपि लुक् भविष्यति कदा कदा भविष्यति यदा सम्बन्धः न स्वीक्रियेत तदा इदानीं पक्षम् उपस्थाप्य प्रमाणम् उपस्थापयति यत्र कृतद्धित समासाश्च इति सूत्रे अप्रत्यय इत्यस्य सम्बन्धः अस्ति मूल अस्माकं तात्पर्यं तत्र अस्ति तत्र प्रमाणम् उपस्थापयति अस्य सम्बन्धे सत्त्वे एव दाक्षी दिदृक्षु इत्यादौ सुपो लुक् न भवति परादिवद्भावेन सुपो लुक् न भवति तदेव उच्यते कि दाक्षी औ दिदृक्षु औ इत्यवस्थायां पूर्वसवर्णे कृते पूर्वान्तवद्भावेन तस्य कृदन्तत्वं परादिवद्भावेन तस्य सुप्त्वम् एवमेव तद्धितस्थलेपि पूर्वान्तवद्भावेन तद्धितान्तत्वम् एवं च परादिवद्भावेन सुप्तत्वं स्वीकृत्य हाँ तस्य हाँ सत्यं सत्यं ध्यानं दातव्यं तस्य समाधानं करिष्यामि इदानीं तु प्रश्नः प्रथमं तावत् पूर्वपक्षः उपस्थापनीयः भवतां प्रश्नः पूर्वपक्षः भवतां प्रश्नः यतो हि उभयतः आश्रयणेनान्तादिवत् इयं यो हि निषेधः वर्तते स च निषेधः कुत्र भवति एकस्मिन्नेव स्थले यदि पूर्वादिवद्भावः परादिवद्भावः समानकाले एव प्रवर्तते तर्हि तत्र किं भवति उभयतः आश्रयणेनान्तादिवत् अत्र उभयतः आश्रयतेनान्तादिवत् अस्य विषयता नास्ति यतो हि पूर्ववर्णे तद्धितान्तत्वं स्वीक्रियते उत्तरवर्णे तर्हि पूर्वादिवद्भावः भिन्नः परादिवद्भावः भिन्नः एकस्यैव वर्णस्य यदि पूर्वान्तवद्भावः परादिवद्भावः प्राप्यते चेत् तदा कर्तुम् इष्टम् अत्र एकस्य भिन्नस्य पूर्वान्तवद्भावः अविष्टः अपरस्य च परादिवद्भावः अविष्टः अधि उभयोः भिन्नस्थलत्वात् अत्र उभयतः आश्रयणेनान्तादिवत् इत्यस्य प्रवृत्ति नास्ति अवगतम् अतएव उच्यते यदि सम्बन्धः न स्वीक्रियते चेत् इदानीं सम्बन्धः अस्ति एतावता सुपो लुक् न भवति सुपः लुक् प्राप्तः औ हाँ धातु अवयवस्य प्रातिपदिकस्य सुपः लुक् भवति हाँ प्रातिपदिक तर्हि ध्यानं दातव्यं कि दाक्षी यदा रूपं जातं तदा तत्र दाक्षी इत्यत्र इकारस्य इदानीं कृदन्त शब्दत्वेन औकारेपि औ यो हि प्रत्ययः अवगतम् तर्हि दाक्षी औ इत्यवस्थायां सुलोपः अस्माभिः उच्यते सुप्लोपः सुप इत्यनेन कस्य ग्रहणम् औ इत्यस्य सुप इत्यनेन कस्य ग्रहणम् औ इत्यस्य इदानीम् औ लोपः अविष्टः अस्ति औ लोपः अविष्टः अस्ति तो यथा हाँ तो प्राक्संज्ञा भविष्यति न अरे प्रत्यांतम अस्ति तदेव तु प्रश्नः मूले आसीत् न यदि कृत इतर भिन्नस्य प्रत्ययस्य प्रातिपदिक संज्ञा न भविष्यति इति यदि न स्वीक्रियेत तदा एव प्रश्नः आसीत् पूर्वस्मिन् काले तत्रैव प्रमाणम् उपस्थापयति कृततर भिन्नस्य प्रत्यय भिन्नस्यैव प्रातिपदिक संज्ञा यदि कृततर भिन्नस्य सत्वे प्रातिपदिक संज्ञा स्यात् तर्हि कृत प्रत्यान्तः शब्दः तद्धित प्रत्यान्तः शब्दः दाक्षी शब्दः अत्र तस्य प्रत्ययस्य सत्वे औकारस्य सुपः लोपः स्यात् कथं लोपः स्यात्
तर्हि उच्यते कृतधित समासास्ति सूत्रेण प्रातिपदिक संज्ञायां सत्यां प्रातिपदिकत्वात् तस्य सुपो लुप प्रसंगः। एवमेव दिदृक्षु इत्यत्रापि इदानीं लोपः न भवति। कथं न भवति? यतो हि कृततर भिन्न प्रत्ययः औ प्रत्ययः स्वप्रत्ययः अस्त्येव इति कृत्वा प्रत्यान्त परियुदासस्य अत्रापि प्रवृत्तौ प्रातिपदिक संज्ञा न भवति। दिदृक्षु इत्यादौ कृतद्धित समासास्य इति सूत्रेण पुनः प्रातिपदिक संज्ञा न भवति। औ दिदृक्षु दीर्घिकारे अवगतम्? अवगतम्? तर्हि एतेन किं ज्ञायते? अत्र अप्रत्यय इत्यस्य सम्बन्धः अस्ति। तर्हि यथा दिदृक्षु इत्यादौ कृदतर भिन्न औ इत्यस्य प्रत्ययस्य सत्वे प्रातिपदिकत्वे सुपो लुक न भवति। एतावता अस्माकं पूर्व उदाहरणेपि कुत्र पूर्व उदाहरणे राजन् इत्यादौपि तत्र प्रातिपदिक संज्ञायाः प्रवृत्तिः स्यात्। तत्र कथं प्रातिपदिक संज्ञा न भवति? यतो हि कृततर भिन्न प्रत्यय सुप्रत्ययस्य सत्वात् कृततर भिन्न सुप्रत्यय भिन्न या तदितर प्रत्यय भिन्नत्वं नास्ति। अतः यदि अत्र असंबंधः न स्यात्, यदि संबंधः न स्यात् तदा किं भविष्यति? इदानीं संबंधः अस्ति, अतएव सुपो लुक। यदि संबंधो न भविष्यति चेत् तदा किं भविष्यति? असंबंधत्वे तु पूर्वान्तत्वेन पूर्वान्तवद्भावः, तर्हि तस्य एकदेशन्यायेन, तर्हि एकदेशन्याये किं भवति? एकदेश विकारे सति अन्यवत् न भवति। तेन न्यायेन अत्रापि कृदन्तत्वम् अत्रापि तद्धितान्तत्वं स्यात् पूर्वान्तवद् भावेन। इकारः अवगतं न? इकार कृत प्रत्ययान्तः अस्ति न वा? तस्य सकृत प्रत्ययान्त औ इत्यत्रापि भविष्यति न वा? दाक्षी इत्यादौ दिदृक्षु इत्यादौ दाक्षी इत्यादौ तद्धितान्त प्रत्ययः, दिदृक्षु इत्यादौ कृदन्त प्रत्ययः। अतएव यदि असंबंधः स्यान्नाम तर्हि पूर्वान्तवद्भावेन दाक्षी इत्यस्यापि कृदन्तत्वात्, दाक्षी इत्यस्यापि ओसो तद्धितान्तत्वात्, दिदृक्षु इत्यस्यापि कृदन्तत्वात् अत्र सुपो लुक प्रसंगः। अतः एतेन ज्ञायते यत् राजनसु इत्यवस्थायां कृदन्तत्वात् प्रातिपदिक संज्ञा न भविष्यति। यतो हि तत्र पूर्वसूत्रात् अप्रत्यय इत्यस्य सम्बन्धः अस्ति। अवगतम्? इदानीम् उच्यते अयं प्रश्नः कि भोः एकत्र पूर्वान्तवद्भावेन किं क्रियते? तद्धितान्तत्वं, परादिवद्भावेन सुप्तत्वं। तर्हि एकस्मिन् स्थले एकस्मिन् लक्ष्ये एव कार्यं भवति चेत् तर्हि उभयतः आश्रयणेनान्तादिवत् इति नियमेन इति सिद्धान्तेन अत्र अन्तवद्भावो न। यदा अन्तवद्भावो न तदा सुप्त्वं न, तदा सुपलोप प्रसंग एव नास्ति, तदुच्यते न। कथम्? अत्र उभयत आश्रयणे नान्तादिवत् अस्याः परिभाषायाः विषयः नास्ति। तस्याः परिभाषायाः विषयः कुत्र भवति? यत्र एकस्मिन्नेव वर्णे एकस्मिन्नेव स्थले यदि पूर्वान्तत्वमादाय अपि कार्यं क्रियते, परादिवद्भावमादाय अपि कार्यं क्रियते चेत् तदा एकस्मिन् आश्रयणे सति अन्तादिवत् कार्यो न भवति। अत्र तस्य विषयता नास्ति इति कृत्वा तस्य प्रवेशः नास्ति। ईकारे एव परादिवद्भावेन प्रत्ययत्वमाश्रित्य ईकारे एव तदादि पूर्वान्तवद्भावेन तद्धितान्तत्वमपि आश्रित्य न एकत्र औ इत्यत्र परादिवद्भावेन कृतत्वम्। इदानीं दाक्षी इत्येव अस्ति। दाक्षी कदा अस्ति?
दाक्षी इत्यत्र पूर्वान्तवद् भावः परान्तवद् भावः परस्य कस्य कृते कम उद्देश्य क्रियते अकारम् उद्देश्य इकारम् उद्देश्य इकारम् उद्देश्य औकारम् उद्देश्य ध्यानं दातुं यदि इकारस्यैव एकस्यैव वर्णस्य स्थाने पूर्वान्तवद् भावः स्यात् परादिवद् भावः स्यात् तदा तु उभयत आश्रयेण नान्तावत् इत्यस्य परिप्रवृत्तिः स्यात्। अत्र किं भवति इकारस्य तावत् परादिवद् भावत्वम् औकारस्य पूर्वान्तवद् भावत्वं भवति तर्हि वर्णद्वयस्य भिन्नकार्यत्वात् उभयत आश्रयेण नान्तादिवत् अस्याः प्रवृत्तिः न। दाक्षि औ इत्यवस्थायामेव दाक्षी औ नहीं दाक्ष हाँ दाक्षी औ इत्येव तदेव अन्तवद् भावः तथैव क्रियते न यदा कार्यं भवति तदेव उच्यते यो अयम् एकादेशः। परन्तु इदानीं दाक्षि औ इत्यवस्था दाक्षी औ नहीं दाक्षी हरस्वीकारः औकारः ध्यानं दातुं दाक्षी पूर्वसवर्णदीर्घः कृतः यदा एकादेश एव न स्यात् तर्हि पूर्वान्तवद् भावः कथम्? तर्हि इदानीं दाक्षि इति एकः एव ईकारः वर्तते। नहीं एक इकारः तु अस्ति परञ्च तस्य स्थाने कः इकारः औकारस्य इकारः औकारस्य यदि औ इत्येव एकस्यैव वर्णस्य अथवा अन्यत्र कुत्रापि इकारस्य एकस्यैव वर्णस्य यदि परादिवद् भावत्वमपि क्रियते चेत् पूर्वान्तवद् भावत्वमपि क्रियते चेत् तदा तु उभयत आश्रयेण नान्तादिवत् इत्यस्य प्रवृत्तिर्भवति। परञ्च अत्र इकारम् उद्दिश्य सुत्वम् आनेतुम् इच्छामि औकारम् उद्दिश्य कृदन्तत्वम् आनेतुम् इच्छामि। औकारम् उद्दिश्य कृदन्तत्वम् आने तर्हि एकस्य पूर्वान्तवद् भावेन कृदन्तत्वं भिन्नं कार्यम् एकस्य परादिवद् भावेन सुप्तत्वं भिन्नं कार्यम्। तर्हि वर्णद्वयस्य पूर्व औकारस्य पूर्वान्तवद् भावः परादिवद् भावः क्रियते चेत् तर्हि पूर्वो यः स्थानिकः वर्णः तं वर्णमुद्दिश्य एव क्रियते। अतएव तादृशोऽयम् एकादेशः स्वपूर्वस्य एकं यदि एकमेव कार्यं स्यात् तदा एकस्य तदा अस्याः परिभाषायाः प्रवृत्ति। अतएव उच्यते अत्र वर्णद्वयस्य भिन्न भिन्न कार्यसत्त्वात् पूर्वान्तत्वं कृदन्त तत्र अपेक्षितमस्ति परादिवद् भावः तत्र अपेक्षितः अस्ति एतावता उभयोः उभयत आश्रयेण नान्तादिवत् तस्याः परिभाषायाः विषयः एव नास्ति तर्हि तस्याः परिभाषायाः प्रवृत्तिः न भविष्यति इति अवगतम्। इदानीम् अयं प्रश्नः अयं पक्षः अतएव दाक्षी दिदिक्षु इत्यादौ परादिवद् भावेन न सुपो लुक्। पुनः कथयति अयि भो भवता किम् उक्तं राजन् इत्यादौ नकारलोपः मूले नकारलोपो न भवति कथं न गी सम्बुद्ध्यो इति निषेध ज्ञापनः। तत्र निषेधः कुत्र भवति? नहीं निषेधः कस्मिन् स्थले न गी सम्बुद्धौ निषेधः सम्बुद्धौ निषेधः तर्हि सुप्रत्ययानां निषेधः सुप्रत्ययानां निषेधः नकारस्य लोपः भवति कदा सुप्रत्ययस्थले न न्य गी सम्बुद्धौ सुप्रत्यय वर्तते है। अरे निषेधः कुत्र भवति? गौ सम्बुद्धौ गौ सम्बुद्धि विभक्ति प्रत्यय सुप्रत्यय है तो तत्र प्रत्यय लक्षणम् आश्रित्य प्रत्यान्त परिदासो न। अरे ध्यानं दातव्यम्। अरे नौगी सम्बुद्धौ इत्यनेन निषेधेन सुप्रत्ययस्थले प्रत्ययलक्षणेन प्रत्यान्त परिदासो न भवति। अयमेव नियमः कर्तुं शक्यते। अहन् इत्यत्र तिङ् प्रत्ययः तिङ् प्रत्ययस्य लोपे सति प्रत्ययलक्षणम् आश्रित्य प्रत्यय परिदासो न इति कथम् न जायते? अरे नौगी संबुद्धि वाली जो सूत्र है सुनो नौगी संबुद्धि जो ये सूत्र है ये प्रत्यय लक्षण का निषेध कहाँ करता है? सुप विभक्ति गी विभक्ति संबुद्धि विभक्ति सुप विभक्ति है जिसको कहा कि भैया ये ज्ञापन कर रहा है कि यदि प्रत्यय लोपे प्रत्यय लक्षण मात्रित्य
प्रत्यांत परिदासो स्यान्नाम तर्हि अत्र न गु संबुद्ध्यो इति निषेध ज्ञापनं व्यर्थम्। अहं कथयामि अनेन सूत्रेण यो हि निषेधः स च निषेधः कुत्र भवति? सुबन्तस्थले। तो सुबन्तस्थले निषेधः एतावता निषेधेन सुबन्तस्थले एव ज्ञापनं कर्तव्यम्। यत् सुबन्तस्थले प्रत्ययलक्षणेन आश्रित्य प्रत्यांत परिदासो न भवति अहन् इत्यत्र तु तिङन्तः। तर्हि अत्र कथं प्रत्ययलोपे प्रत्ययलक्षणम् आश्रित्य प्रत्यांत परिदासः स्वीक्रियते? कथं न लोप प्रसंगः नास्ति इति उच्यते? नहीं अवगतम्? अयमेव कथयति शब्दरत्नकारः अयिभो प्रश्नमुखेन अयं प्रश्नः वर्तते। संस्कृत शास्त्रस्य वैशिष्ट्यम् अस्ति यावत्यः शङ्काः यावन्तः सन्देहाः भवन्ति तेषां सर्वेषां सन्देहानां तासां सर्वासाम् आशङ्कानां प्रश्नानाम् उत्तरम् एव शास्त्रे भवति। प्रश्नस्तु टीका माध्यमेन गुरुपरम्परा माध्यमेन उपलभ्यते। यदि तादृश परंपरा नास्ति चेत् तर्हि अध्ययनं कर्तुं न शक्यं। यतोहि पुत्र शास्त्रस्य सिद्धान्तनिर्णयजनकत्वौचित्या शास्त्रस्य निर्णयजनकत्वम् अस्ति। अतएव यो हि निर्णयः वर्तते स निर्णयः कस्मिन् विषये अयं निर्णयः इति पूर्वं तु अस्माभिः ज्ञातव्यः एव। तर्हि प्रश्नः एव नावगतः कथं तस्य कस्य उत्तरम् अहं पठामि इति न जाने। न समझे अवगतम्? अरे इदानीं किम् उच्यते अयं ऋलिके अङ्गयो छायव्रट्लने एवङ्गणम् इति माहेश्वराणि सूत्राणि। इति माहेश्वराणि कथम् उक्तम् इति माहेश्वराणि सूत्राणि? अरे महेश्वरात् आगतानि तेन किं कर्तव्यम्? कस्मात् आगतानि नवागतानि किम् अस्माकं तात्पर्यम्? अयम् इति सूत्रम् अस्ति कार्यं कर्तव्यम् अस्ति प्रत्याहार निर्माणं कार्यं कर्तव्यं करिष्यामि। कथम् इति उच्यते इति माहेश्वराणि सूत्राणि? नहीं आए? अरे भाई ये कोई आवश्यक है कि किसी गाने को सुनकर के यदि कस्यचित् गानं श्रुत्वा आनन्दस्य अनुभवं करोमि चेत् तर्हि अस्य गानस्य गायकः कः लेखकः कः इति यावत् ज्ञानं नास्ति तदा आनन्दस्य अनुभूतिः न भविष्यति इति तु नास्ति। तस्य ज्ञानं नास्ति तथापि अनुभूतिः भवत्येव न वा? यदा अनुभूतिः भवत्येव एवमेव अयुन् इति सूत्रमस्ति प्रत्याहार निर्माणं करिष्यामि एवमेवं कार्यं करिष्यामि। केन लिखितं केन दत्तं कुतः आयातं तद् किं तात्पर्यम्? कथम् उक्तम् इति माहेश्वराणि सूत्राणि? नहीं अतएव शास्त्रम् अध्येतव्यम्। किमुच्यते तत्र? इति माहेश्वराणि सूत्राणि एकेनैव पदेन अस्य व्याकरणस्य वैशिष्ट्यं बोधयति। नेदं व्याकरणं कस्यचित् मनुष्यविशेषस्य रचना। अतएव मनुष्यस्य रचना नास्ति इति कृत्वा अत्र सन्देहस्य अवसरः नास्ति। एतावता अयम् असन्दिग्धं शास्त्रम् अयं सन्देहरहितं शास्त्रं व्याकरणम्। अत्र सन्देहस्य अवसरः नास्ति। यतोहि मनुष्यः भवतु नाम परञ्च मनुष्यः सर्वज्ञः न भवति। एतावता कश्चन तत्र दोषः भवत्येव। तर्हि यदि अस्य कस्यचित् कर्ता यदि मनुष्यः स्यान्नाम कथंचित् दोषस्य आशंका अवगतम्? यदि च इदं व्याकरणम् अनादि परंपरया अस्माभिः प्राप्तम् एतावता यथा वेदस्य अनादित्वं तद्वदेव अस्य व्याकरणस्य अनादित्वम्। वेदवद् अस्य व्याकरणस्य अनादित्वं यथा वेदो नित्यः तद्वदेव व्याकरणमपि अयं नित्यः। अतः एतावता इदं व्याकरणं नित्यशास्त्रम् इदं व्याकरणम् असन्दिग्धशास्त्रम् इदं व्याकरणम् अनादिशास्त्रम् इति प्रतिबोधयितुम् एकेन शब्देन कथयति इति माहेश्वराणि सूत्राणि। तर्हि किमस्य प्रयोजनम्?
स्वतः एव कथयति अनादिसंज्ञार्थानि इति। तर्हि सर्वेषां प्रश्नानाम् उत्तरं शास्त्रे प्रसिद्धमस्ति। प्रश्नस्तु अस्माभिः अन्तव्यज्ञः तावत् टीकामाध्यमेन गुरुपरम्परामाध्यमेन। तर्हि अत्र उच्यते भवता नौगी सम्बुद्ध्यो इति सूत्रेण निषेधज्ञापनेन एवं भवता उच्यते यत् प्रत्ययलक्षणमाश्रित्य प्रत्यान्तपरिदासो न प्रवर्तते। अहं कथयामि अयि भोः अयं तु निषेधः सुबन्तस्थले वर्तते। सुबन्तस्थले यदि वर्तते चेत् तर्हि तस्य निषेधः निषेधज्ञापनेन तिङन्तस्थले प्रत्यान्तपरिदासो न प्रवर्तते इति ज्ञापनं कथम् इति शब्दरत्नकारः तदभिप्रायं स्फोरयति। किम् अत्र उच्यते न च शुभलोपविषयकम् एव ज्ञापकम्। एवं न वक्तव्यं यत् शुभलोपविषयकम् एव इदं ज्ञापकं भविष्यति। कथं ज्ञापकं भविष्यति इति ज्ञातम्। एवं न वक्तव्यं कथमिति चेत् असतिवादके प्रमाणानां सामान्ये पक्षपातः इत्यर्थस्यापि ज्ञापना। यदि कश्चन विशेष बाधको न भवति, यदि बाधको न भवति, विशेष स्थलं न भवति, विशेष प्रदर्शनं न भवति चेत् तर्हि सामान्येन यो हि नियमः भवति स च नियमः सामान्य नियमः भवति, सर्वत्र प्रवर्तते। सर्वत्र एतावता अयं यो हि निषेधः तेन निषेधेन यो इदं यज्ञापनम् अस्माभिः क्रियते प्रत्ययलक्ष प्रत्ययपरिदासो न भवति स च नियमः विशेषबाधकाभावात् सामान्य स्थले सर्वत्र प्रवर्तते। एतावता यथा सुबन्तस्थले अस्य प्रवृत्तिः एतावता तिङन्तस्थलेपि प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन प्रत्यान्तपरिदासो न प्रवर्तते इति ज्ञापने न कश्चन दोषः, तज्ज्ञापनं भवत्येव। अवगतम्? अतएव एवं तदेव उच्यते न च शुभलोपविषयकम् इति ज्ञापकम् असतिवादके प्रमाणानां सामान्ये पक्षपातः इत्यर्थस्यापि ज्ञापकम्। अन्यथा यदि एवं न स्वीक्रियते चेत् तर्हि राजपुरुषौ इत्यादौ नकारस्य लोपः न स्यात्। नकारस्य यो हि लोपः स च लोपः न स्यात्। सम्यक् जातं किल? ओहो एतदर्थमेव तो एकमेव प्रसंग समाप्य करिष्यामि। तर्हि अत्र किम् उच्यते यदि एवं न स्वीक्रियते, किं न स्वीक्रियते अस्य ज्ञापनस्य तिङन्तस्थले अर्थात सामान्य स्थले प्रवृत्तिः नास्ति। यदि एवं न स्वीक्रियते चेत् तर्हि अहं कथयामि अयि भोः न गी सम्बुद्ध्यो इति सूत्रेण कुत्र निषेधः भवति? न गी स्थले तर्हि तत्र विशेष निर्देशः न गी स्थले सम्बुद्धि स्थले एव अस्ति। तदतिरिक्त स्थले तु न भविष्यति। तदतिरिक्त स्थले तु यदि एवं क्रियते चेत् न गी माने गी स्थले सम्बुद्धि स्थले सुलोपो न भवति। भवान् इदानीं किं कथयति सर्वत्र सामान्य नियमः न प्रवर्तते इत्येव स्वीक्रियते। मया तु एवम् उच्यते यदि विशेष बाधको न भवति चेत् नियमस्य प्रवृत्तिः सर्वत्र भवति। अतः सुबन्तस्थले भविष्यति, तिङन्तस्थले भविष्यति। भवान् कथयति नैव विशेषस्थले एव भविष्यति। तो विशेषस्थले एव भविष्यति चेत् तर्हि अहं पृच्छामि अनेन सूत्रेण कुत्र निषेधः? गी स्थले सम्बुद्धि स्थले स्थलद्वये न। तर्हि तद् भिन्नस्थले कथं? तद् भिन्नस्थले तु न लोपः न भविष्यति। क्योंकि यतो हि विशेष विधानं तु स्थलद्वये प्रदत्तं। तर्हि राजन् शब्दात् तत्पुरुषे राजन् पुरुषः राज्ञः पुरुषः इति समासे जाते कृते कार्यकालपक्षे राजन् इत्यवस्थायां कार्यकालपक्षे औ आगमिष्यति। प्रत्यान्तलक्षणेन प्रत्यान्तपरिदासः प्रवर्तते, प्रातिपदिकसंज्ञा न भविष्यति, तर्हि नकारलोपो न भविष्यति। तर्हि एवं तु भवता न उच्यते वक्तुं शक्यते यत् अत्र सामान्य नियमः प्रवर्तते। यतो हि भवता विशेष नियमः स्वीक्रियते। विशेष नियमस्तु गी स्थले सम्बुद्धि स्थले भविष्यति, सुस्थले तु नस्य स्थले तु
न भविष्यति तर्हि राजपुरुषौ इत्यादौ कथं न लोप प्रसंगः अत्र न लोपः न भविष्यति। अतएव अहं कथयामि असति बाधके यदि बाधकत्वं नास्ति चेत् तर्हि नियमस्य प्रवृत्तिः सर्वत्र भवति। एतावता नौगी सम्बुद्ध्यो इति सूत्रेण एवं न वक्तुं शक्यते यत् अनेन सूत्रेण सुप प्रत्यय स्थले निषेध विधेय विधान सामर्थ्यात् अहन ति इत्यत्र तिवस्थले तिङन्त स्थले कथम् अनेन प्रत्ययलोप लक्षणेन प्रत्यन्त परिदासो न प्रवर्तते इति उच्यते इति वक्तुं न युक्तम्। यतो हि यदि एवं कृत्वा विशेष विधानं स्वीक्रियते चेत् तर्हि गी स्थले सम्बुद्धि स्थले एव तस्य निषेधस्य प्रवृत्तौ राज पुरुषः इत्यादौ तस्य प्रवृत्तिः न स्यात्। तत्र कथं लोपः यदा सामान्य पक्षपातः कथं लोपः तो चाहे भवतु नाम गी स्थले भवतु सुस्थले भवतु अन्यस्मिन् सुस्थले भवतु तिङन्त स्थले भवतु सर्वत्रापि अनेन निषेधेन एतत् ज्ञानं भवति यत् प्रत्ययलोपे प्रत्ययलक्षणम् इति आश्रित्य यत्र कार्यं भवति तत्र प्रत्यान्त परिदासो न प्रवर्तते इति एकः पक्षः समागतः। तदेव उच्यते स्पष्टाचेयं रीति सर्वधातुकमपि इति सूत्रभाष्ये एवं प्रकारेण रीतिः प्रदर्शिता अस्ति शास्त्र प्रवर्तये सा रीतिः। तर्हि इत्थम् एकः प्रसङ्गः समाप्तः। अन्यः प्रसङ्गः तत्र प्रत्यान्त परिदासस्य किं फलम् अस्य चर्चा पुनः करिष्यामः।